Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Gopika Gita. This prayer is taken from the 10th chapter of Bhagavata, the story of Lord Vishnu as told to King Jayamejaya by Sage Sukha. Gopi is a Sanskrit word originating from the word Gopa. Gopi is also called as supreme knowledge. These beautiful verses reveal the staunch devotion of young maidens of cowherds of Yadava clan to Lord Krishna. Chalasi yad vrajaj Krishna charayan pasoon nalina sundaram Krishna nathate padam shilatrunankurai Krishna सीदतीतिनः कलिलतां मन कृष्ण कान्त गच्छति चलसि यद्व्रजात् कृष्ण चारयन् पशून् नलिनसुन्दरं कृष्ण नाथते पदं शिलतृणाङ्कुरै कृष्ण सीदतीतिनः कलिलतां मन कृष्ण कान्त गच्छति चलसि यद्व्रजात् कृष्णाचारयन् पशून् नलिनसुन्दरं कृष्णानाथते पदं शिलतृणाङ्कुरै कृष्णासीदतीतिनः कलिलतां मन कृष्णाकान्त गच्छति दिनपरीक्षये कृष्ण नीलकुन्तलैः वनरुहाननं कृष्ण विभ्रदावृतं घनरजस्वलं कृष्ण दर्शयन्मुहुः मनसि न स्मरं कृष्ण वीरयच्छसि दिनपरीक्षये कृष्ण नीलकुन्तलैः वनरुहाननं कृष्ण विभ्रदावृतं घनरजस्वलं कृष्ण दर्शयन्मुहुः मनसि न स्मरं कृष्ण वीरयच्छसि दिनपरीक्षये कृष्ण नीलकुन्तलैः वनरुहाननं कृष्ण विभ्रदावृतं घनरजस्वलं कृष्ण दर्शयन्मुहुः मनसि न स्मरं कृष्ण वीरयच्छसि प्रणतकामदं कृष्ण पद्मजार्चितं धरणिमण्डनं कृष्ण ध्येयमापदि चरणपङ्कजं कृष्ण शन्तमं च ते रमणनस्तनेषु कृष्ण वर्पयादिहन् प्रणतकामदं कृष्ण पद्मजार्चितं धरणिमण्डनं कृष्ण ध्येयमापदि चरणपङ्कजं कृष्ण शन्तमं च ते रमणनस्तनेषु कृष्ण वर्पयादिहन् प्रणतकामदं कृष्ण पद्मजार्चितं धरणिमण्डनं कृष्ण ध्येयमापदि चरणपङ्कजं कृष्ण शन्तमं च ते रमणनस्तनेषु कृष्ण वर्पयादिहन् सुरतवर्धनं कृष्ण शोकनाशनं स्वरितवेणुना कृष्ण सुष्ठुचुम्बितम् इतररागवी कृष्ण स्मारणं नृणां वितरवीरन कृष्ण तेदरामृतम् सुरतवर्धनं कृष्ण शोकनाशनं स्वरितवेणुना कृष्ण सुष्ठुचुम्बितम् इतररागवी कृष्ण स्मारणं नृणां वितरवीरन
कृष्णा तेदरामृतम् सुरतवर्धनं कृष्णाशोकनाशनं स्वरितवेणुना कृष्णाशुष्टुचुम्बितम् इतररागवी कृष्णास्मारणं नृणां वितरवीरन कृष्णा तेदरामृतम् अटति यद्भवान् कृष्णा अन्नि काननं त्रुटिर्युगायते कृष्णा त्वामपश्यतां कुटिलकुन्तलं कृष्णा श्रीमुखं च ते जड उदीक्षतां कृष्णा पक्ष्मकुदृशाम् अटति यद्भवान् कृष्णा अन्नि काननं त्रुटिर्युगायते कृष्णा त्वामपश्यतां कुटिलकुन्तलं कृष्णा श्रीमुखं च ते जड उदीक्षतां कृष्णा पक्ष्मकुदृशाम् अटति यद्भवान् कृष्णा हन्निकाननं त्रुटिर्युगायते कृष्णा त्वामपश्यतां कुटिलकुन्तलं कृष्णा श्रीमुखं च ते जड उदीक्षतां कृष्णा पक्ष्मकुदृशाम् पतिसुतान्वय कृष्णा भातृबान्धवान् अतिविलङ्घ्यते कृष्णा अन्त्यच्युतागताः गतिविदस्तवोत् कृष्णा गीतमोहिताः कितवयोषित कृष्णा कस्त्यजेन्निशि पतिसुतान्वय कृष्णा भातृबान्धवान् अतिविलङ्घ्यते कृष्णा अन्त्यच्युतागताः गतिविदस्तवोत् कृष्णा गीतमोहिताः कितवयोषित कृष्णा कस्त्यजेन्निशि पतिसुतान्वय कृष्णा भातृबान्धवान् अतिविलङ्घ्यते कृष्णा अन्त्यच्युतागताः गतिविदस्तवोत् कृष्णा गीतमोहिताः कितवयोषित कृष्णा कस्त्यजेन्निशि यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare Hare
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.